जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। 11 श्लोकः। कायेन मनसा बुद्ध्या केवलैः इन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा आत्मशुद्धये। ओम। गीताचार्यः श्रीकृष्णपरमात्मा सार्जुनम् अस्मान् सर्वान् कर्मसन्न्यासयोगं शिक्षयति। परमात्मा वदति, अर्जुन, आत्मनः शुद्धीकरणम् आवश्यकम्। आत्मनः किं जातं? दूषितमस्ति। कथं? तव कर्मभिः। कदा आरभ्य? अज्ञातकालात् एव। पूर्वजन्मसु कृतकर्मणः कारणात् कर्मबन्धनः उत्पादितः। इदानीम् आत्मा एतेन कर्मबन्धेन संवेष्टितो अस्ति। एषः कर्मबन्धनः नाशितः निवृत्तः च भवति चेत् आत्मा शुद्धः भवति। आत्मानं कथं शुद्धं करणीयं? कर्मबन्धनं निवारय। कर्मबन्धनं कथं निवारयितुं शक्यते? कर्मभिः एव कर्मबन्धनम् उत्पादितः भवति। बन्धनं निवारयितुं कार्याणि करणीयानि। कदापि कर्माणि न स्तम्भते। कर्मभिः एव कर्माणि शुद्धाः भवन्ति, किञ्चित् विवर्तनेन। पूर्वं कार्याणि कथं कृतवान्? अहम् एतत् करोमि, अहं मदर्थं करोमि, तथा कर्मफलानि अपि मम एव इति भावनया स्वकर्मान् कृतवान्। अतः कर्मबद्धो अभवत्। इदानीम् अत्र किं करणीयं? कर्मफलानि त्यक्तव्यानि। कर्मफलानि प्राप्तुं स्थिताम् अपेक्षां त्यक्तव्यम्। अस्मिन् शरीरे वसति इति कारणात् कर्माणि कर्तव्यानि। कर्माणि अनिवार्याणि, अतः इन्द्रियाणि स्वकर्म कुर्वन्ति। एवं विचिन्त्य कायेन मनसा बुद्ध्या च आत्मध्यानं कुर्वन् स्वकर्माणि कुरु। एवं स्वकर्माणि करोषि चेत् कर्मफलं प्राप्स्यसि, परन्तु कदापि कर्मफलेषु आसक्तः न भवसि। एवंविधविचारैः कृतानि कार्याणि ज्ञाने परिसमाप्यन्ते। अनेन ज्ञानेन आत्मा पूर्वजन्मकृतकर्मबन्धेषु शुद्धः भवति। एवं श्रीकृष्णपरमात्मा आत्मशुद्धीकरणार्थम् उत्तमां प्रक्रियां वर्णयति। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः वयं सर्वे आत्मशोधयितुम् एताम् उत्तमां प्रक्रियाम् अनुसरयितुं प्रयत्नं कुर्मः, तथा परमात्मनः वचनानि पालयामः। कायेन मनसा बुद्ध्या केवलैः इन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा आत्मशुद्धये। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च।
श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा, तपः, यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् 8 प्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। कायेन मनसा बुद्ध्या केवलैः इन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा आत्मशुद्धये। ॐ कायेन मनसा बुद्ध्या केवलैः इन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा आत्मशुद्धये। श्रीमन्नारायण, करिष्ये वचनं तव। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण।